ओम श्री गणेशाय नमः। अथ श्री गणेश कवचम्। त्यागेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे। त्रेतायां तु मयूरवाहनमिमं षड्बाहुकं सिद्धिदम्। द्वापारे तु गजाननं युगभुजं रक्तांगरागं विभुम्। तुर्ये तु द्विभुजं सितांगरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु परमात्मा परात्परः। अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः। ललाटं काश्यपः पातु भ्रूयुगन्तो महोदरः। नयने भालचन्द्रस्तु गजास्यत्वोष्ठपल्लवौ। जिह्वां पातु गणक्रीडाश् चिबुकं गिरिजासुतः। वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः। श्रवणौ पाशपाणिस्तु नासिकायां चिन्तितार्थदः। गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः। स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः। हृदयं गणनाथस्तु हेरम्बोजठरं महान्। धराधरः पातु पार्श्वे पृष्ठं विघ्नहरः शुभः। लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः। गणक्रीडो जानुजङ्घे ऊरो मङ्गलमूर्तिमान्। एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु। क्षिप्रप्रसादनो बाहु पाणि आशा प्रपूरकः। अङ्गुलीश्च नखान् पातु पदमहस्तोरिनाशनः। सर्वाङ्गानि मयूरेषु विश्वव्यापी सदावतु। अनुक्तमपि यतस्थानं धूम्रकेतुः सदावतु। आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु। प्राच्यां रक्षतु बुद्धिश आग्नेय्यां सिद्धिदायकः। दक्षिणस्य मुमापुत्रौ नैऋत्यां तु गणेश्वरः। प्रतीच्यां विघ्नहर्ताव्याद् वायव्यां गजकर्णकः। कौबेर्यां निधिपः पाया दीशान्यामीशनन्दनः। दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृतं। राक्षसासुरवेताल ग्रहभूतपिशाचतः। पाशाङ्कुशधरः पातु रजः सत्त्वं तमः स्मृतिं। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं दयां कुलं। वपुरधनं च धान्यं च गृहान् दारान् सुतान् सखीन्। सर्वायुधधरः पौत्रान् मयूरेशो वतात् सदा। कपिलो जाविकं पातु गवाश्च विकटोऽवतु। भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः। न भयं जायते तस्य यक्षरक्षः पिशाचतः। त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत्। यात्राकाले पठेत् यस्तु निर्विघ्नेन फलं लभेत्। युद्धकाले पठेद्यस्तु विजयं प्राप्नुयात् ध्रुवम्। मारणोच्चाटनाकर्ष स्तम्भमोहनकर्मणि सप्तवारं पठेद्यस्तु दिनानामेकविंशतिं। तत फलमवाप्नोति साधको नात्र संशयः। एकविंशतिवारं च पठेत्तावत् दिनानि यः। कारागृहे गतं सद्यो राज्ञा वन्द्यं च मोचयेत्। राजदर्शनवेलायां पठेदेतद् त्रिवारतः। स राजानं वशं नीत्वा प्रकृतिं च सभां जयेत्। इदं गणेशकवचं मुद्गलेन समीरितं। कश्यपाय च तेनाथ माण्डव्याय महर्षये। मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं। न देयं भक्तिहीनाय देयं श्रद्धावते शुभं। सर्वरक्षाकरं सर्व मनः कामप्रपूरकम्। अनेनास्य कृता रक्षा
न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवसम्भवा श्रीधूमावती कवच श्रीपार्वत्युवाच धूमावत्यर्चनं शम्भो श्रुतं विस्तरतो मया कवचं श्रोतुमिच्छामि तस्यादेव वदस्व मे श्रीभैरव उवाच शृणु देवी परं गुह्यं न प्रकाश्यं कलौ युगे कवचं श्रीधूमावत्या शत्रुनिग्रहकारक ब्रह्माद्या देवी सततं यदवशादरिघातिनः योगिनो भव शत्रुघ्ना यस्या ध्यानप्रभावतः ॐ अस्य श्रीधूमावती कवचस्य पिप्पलादऋषिः अनुष्टुप् छन्दः श्रीधूमावती देवता धूमबीजं स्वाहा शक्तिः धूमावती कीलकं शत्रुहनने पाठे विनियोगः ॐ धूमबीजं मे शिरः पातु धूम्ललाटं सदावतु धूमानेत्रयुगं पातु वती कर्णौ सदावतु दीर्घातोदरमद्येतु नाभिं मे मलिनाम्बरा शूर्पहन्ता पातु गुह्यं रुक्षा रक्षतु जानुनी मुखं मे पातु भीमाख्या स्वाहा रक्षतु नासिकां सर्वं विद्यावतु कण्ठं विवर्णा बाहुयुग्मकं चञ्चला हृदयं पातु धृष्टा पार्श्वं सदावतु धूमहस्ता सदा पातु पादौ पातु भयावहा प्रवृद्धरो मातु वृषां कुटिला कुटिलेक्षणा श्रुतपिपासार्दिता देवी भयदा कलहप्रिया सर्वाङ्गं पातु मे देवी सर्वशत्रुविनाशिनी इति ते कवचं पुण्यं कथितं भुवि दुर्लभं न प्रकाश्यं न प्रकाश्यं न प्रकाश्यं कलौ युगे पठनीयं महादेवी त्रिसन्ध्यं ध्यानतत्परेः दुष्टाभिचारो देवेशी तदगात्रं नैव संस्पृशेत् त्यागेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायान्तु मयूरवाहनमिमं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं काश्यपः पातु भ्रूयुगन्तो महोदरः नयने भालचन्द्रस्तु गजास्यत्वोष्ठपल्लवौ जिह्वां पातु गणक्रीडाश् चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशपाणिस्तु नासिकायां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बोजठरं महान् धराधरः पातु पार्श्वे पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुजङ्घी ऊरो मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलीश्च नखान् पातु पदमहस्तोरिनाशनः सर्वाङ्गानि मयूरेषु विश्वव्यापी सदावतु अनुक्तमपि यतस्थानं धूम्रकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धिश आग्नेय्यां सिद्धिदायकः दक्षिणस्य मुमापुत्रौ नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्याद् वायव्यां गजकर्णकः कौबेर्यां निधिपः पाया दीशान्यामीशनन्दनः दिवाव्यादेकदन्तस्तु
रात्रौ सन्ध्यासु विघ्नहृतं राक्षसासुरवेताल ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वं तमः स्मृतिं ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं दयां कुलं वपुरधनं च धान्यं च गृहान् दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जाविकं पातु गवाश्च विकटोऽवतु भूर्जपत्रे लिखित्वेदं य कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेत् यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं प्राप्नुयात् ध्रुवम् मारणोच्चाटनाकर्ष स्तम्भमोहनकर्मणि सप्तवारं पठेद्यस्तु दिनानामेकविंशतिं तत फलमवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावत् दिनानि यः कारागृहे गतं सद्यो राज्ञा वन्द्यं च मोचयेत् राजदर्शनवेलायां पठेदेतद् त्रिवारतः स राजानं वशं नीत्वा प्रकृतिं च सभां जयेत् इदं गणेशकवचं मुद्गलेन समीरितं कश्यपाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं सर्वरक्षाकरं सर्व मनः कामप्रपूरकम् अनेनास्य कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवसम्भवा श्रीधूमावती कवचम् श्रीपार्वत्युवाच धूमावत्यर्चनं शम्भो श्रुतं विस्तरतो मया कवचं श्रोतुमिच्छामि तस्यादेव वदस्व मे श्रीभैरव उवाच शृणु देवी परम गुह्यं न प्रकाश्यं कलौ युगे कवचं श्रीधूमावत्या शत्रुनिग्रहकारकं ब्रह्माद्या देवी सततं यद्वशादरिघातिनः योगिनो भव शत्रुघ्ना यस्या ध्यानप्रभावतः ॐ अस्य श्रीधूमावती कवचस्य पिप्पलाद ऋषिः अनुष्टुप् छन्दः श्रीधूमावती देवता धूम बीजं स्वाहा शक्तिः धूमावती कीलकं शत्रुहनने पाठे विनियोगः ॐ धूम बीजं मे शिरः पातु धूम ललाटं सदावतु धूमानेत्रयुगं पातु वती कर्णौ सदावतु दीर्घातोदरमध्येतु नाभिं मे मलिनाम्बरा शूर्पहन्ता पातु गुह्यं वृक्षा रक्षतु जानुनी मुखं मे पातु भीमाख्या स्वाहा रक्षतु नासिकां सर्वं विद्यावतु कण्ठं विवर्णा बाहुयुग्मकं चञ्चला हृदयं पातु धृष्टा पार्श्वं सदावतु धूमहस्ता सदा पातु पादौ पातु भयावहा प्रवृद्धरो मातु वृषां कुटिला कुटिलेक्षणा श्रुतपिपासार्दिता देवी भयदा कलहप्रिया सर्वाङ्गं पातु मे देवी सर्वशत्रुविनाशिनी इति ते कवचं पुण्यं कथितं भुवि दुर्लभं न प्रकाश्यं न प्रकाश्यं न प्रकाश्यं कलौ युगे पठनीयं महादेवी त्रिसन्ध्यं ध्यानतत्परेः दुष्टाभिचारो देवेशी तदगात्रं नैव संस्पृशेत् त्यागेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनमिमं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः
अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं काश्यपः पातु भ्रूयुगन्तो महोदरः नयने भालचन्द्रस्तु गजास्यत्कोष्ठपल्लवौ जिह्वां पातु गणक्रीडाश् चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्ष्यतु दुर्मुखः श्रवणौ पाशपाणिस्तु नासिकायां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बोजठरं महान् धराधरः पातु पार्श्वे पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुजङ्घे ऊरो मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलीश्च नखान् पातु पदमहस्तोरिनाशनः सर्वाङ्गानि मयूरेषु विश्वव्यापी सदावतु अनुक्तमपि यतस्थानं धूम्रकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्ष्यतु बुद्धिश आग्नेय्यां सिद्धिदायकः दक्षिणस्य मुमापुत्रौ नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्याद् वायव्यां गजकर्णकः कौबेर्यां निधिपः पाया दीशान्यामीशनन्दनः दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृतं राक्षसासुरवेताल ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वं तमः स्मृतिं ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं दयां कुलं वपुरधनं च धान्यं च गृहान् दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जाविकं पातु गवाश्च विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्ष्यः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेत् यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं प्राप्नुयात् ध्रुवं मारणोच्चाटनाकर्ष स्तम्भमोहनकर्मणि सप्तवारं पठेद्यस्तु दिनानामेकविंशतिं तत फलमवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावत् दिनानि यः कारागृहे गतं सद्यो राज्ञा वन्द्यं च मोचयेत् राजदर्शनवेलायां पठेदेतद् त्रिवारतः स राजानं वशं नीत्वा प्रकृतिं च सभां जयेत् इदं गणेशकवचं मुद्गलेन समीरितं कश्यपाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं सर्वरक्षाकरं सर्व मनः कामप्रपूरकम् अनेनास्य कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवसम्भवा श्रीधूमावती कवचम् श्रीपार्वत्युवाच धूमावत्यर्चनं शम्भो श्रुतं विस्तरतो मया कवचं श्रोतुमिच्छामि तस्यादेव वदस्व मे श्रीभैरव उवाच शृणु देवी परं गुह्यं न प्रकाश्यं कलौ युगे कवचं श्रीधूमावत्या
शत्रुनिग्रहकारक ब्रह्माद्या देवी सततं यदवशादरिघातिनः योगिनो भवशत्रुघ्ना यस्या ध्यानप्रभावतः ॐ अस्य श्रीधूमावती कवचस्य पिप्पलादऋषिः अनुष्टुप्छन्दः श्रीधूमावती देवता धूमबीजं स्वाहा शक्तिः धूमावती कीलकं शत्रुहनने पाठे विनियोगः ॐ धूमबीजं मे शिरः पातु धूम्ललाटं सदावतु धूमानेत्रयुगं पातु वतीकर्णौ सदावतु दीर्घातोदरमध्येतु नाभिं मे मलिनाम्बरा शूर्पहन्ता पातु गुह्यं वृक्षा रक्षतु जानुनी मुखं मे पातु भीमाख्या स्वाहा रक्षतु नासिकां सर्वं विद्यावतु कण्ठं विवर्णा बाहुयुग्मकं चञ्चला हृदयं पातु धृष्टा पार्श्वं सदावतु धूमहस्ता सदा पातु पादौ पातु भयावहा प्रवृद्धरो मातु वृषां कुटिला कुटिलेक्षणा श्रुतपिपासार्दिता देवी भयदा कलहप्रिया सर्वाङ्गं पातु मे देवी सर्वशत्रुविनाशिनी इति ते कवचं पुण्यं कथितं भुवि दुर्लभं न प्रकाश्यं न प्रकाश्यं न प्रकाश्यं कलौ युगे पठनीयं महादेवी त्रिसन्ध्यं ध्यानतत्परेः दुष्टाभिचारो देवेशी तदगात्रं नैव संस्पृशेत् त्यागेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायान्तु मयूरवाहनमिमं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं काश्यपः पातु भ्रूयुगन्तो महोदरः नयने भालचन्द्रस्तु गजास्यत्वोष्ठपल्लवौ जिह्वां पातु गणक्रीडाश् चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशपाणिस्तु नासिकायां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बोजठरं महान् धराधरः पातु पार्श्वे पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुजङ्घे ऊरो मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलीश्च नखान् पातु पदमहस्तोरिनाशनः सर्वाङ्गानि मयूरेषु विश्वव्यापी सदावतु अनुक्तमपि यतस्थानं धूम्रकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धिश आग्नेय्यां सिद्धिदायकः दक्षिणस्य मुमापुत्रौ नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्याद् वायव्यां गजकर्णकः कौबेर्यां निधिपः पाया दीशान्यामीशनन्दनः दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृतं राक्षसासुरवेताल ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वं तमः स्मृतिं ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं दयां कुलं वपुरधनं च धान्यं च गृहान् दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा
कपिलो जाविकं पातु गवाश्च विकटोऽवतु भूर्जपत्रे लिखित्वेदं य कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेत् यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं प्राप्नुयात् ध्रुवम् मारणोच्चाटनाकर्ष स्तम्भमोहनकर्मणि सप्तवारं पठेद्यस्तु दिनानामेकविंशतिं तत फलमवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावत् दिनानि यः कारागृहे गतं सद्यो राज्ञा वन्द्यं च मोचयेत् राजदर्शनवेलायां पठेदेतद् त्रिवारतः स राजानं वशं नीत्वा प्रकृतिं च सभां जयेत् इदं गणेशकवचं मुद्गलेन समीरितं कश्यपाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं सर्वरक्षाकरं सर्व मनः कामप्रपूरकम् अनेनास्य कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवसम्भवा श्रीधूमावती कवचम् श्रीपार्वत्युवाच धूमावत्यर्चनं शम्भो श्रुतं विस्तरतो मया कवचं श्रोतुमिच्छामि तस्यादेव वदस्व मे श्रीभैरव उवाच शृणु देवी परम गुह्यं न प्रकाश्यं कलौ युगे कवचं श्रीधूमावत्या शत्रुनिग्रहकारकं ब्रह्माद्या देवी सततं यदवशादरिघातिनः योगिनो भव शत्रुघ्ना यस्या ध्यानप्रभावतः ॐ अस्य श्रीधूमावती कवचस्य पिप्पलाद ऋषिः अनुष्टुप् छन्दः श्रीधूमावती देवता धूम बीजं स्वाहा शक्तिः धूमावती कीलकं शत्रुहनने पाठे विनियोगः ॐ धूम बीजं मे शिरः पातु धूम ललाटं सदावतु धूमानेत्रयुगं पातु वती कर्णौ सदावतु दीर्घातोदरमध्येतु नाभिं मे मलिनाम्बरा शूर्पहन्ता पातु गुह्यं वृक्षा रक्षतु जानुनी मुखं मे पातु भीमाख्या स्वाहा रक्षतु नासिकां सर्वं विद्यावतु कण्ठं विवर्णा बाहुयुग्मकं चञ्चला हृदयं पातु धृष्टा पार्श्वं सदावतु धूमहस्ता सदा पातु पादौ पातु भयावहा प्रवृद्धरो मातु वृषां कुटिला कुटिलेक्षणा श्रुतपिपासार्दिता देवी भयदा कलहप्रिया सर्वाङ्गं पातु मे देवी सर्वशत्रुविनाशिनी इति ते कवचं पुण्यं कथितं भुवि दुर्लभं न प्रकाश्यं न प्रकाश्यं न प्रकाश्यं कलौ युगे पठनीयं महादेवी त्रिसन्ध्यं ध्यानतत्परेः दुष्टाभिचारो देवेशी तदगात्रं नैव संस्पृशेत् त्यागेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनमिमं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं काश्यपः पातु भ्रूयुगन्तो महोदरः नयने भालचन्द्रस्तु गजास्यत्कोष्ठपल्लवौ जिह्वां पातु गणक्रीडाश् चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशपाणिस्तु
नासिकायां चिन्तितार्थदः गणेशस्तो मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वे पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुजङ्घी ऊरो मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलीश्च नखान् पातु पदमहस्तोरिनाशनः सर्वाङ्गानि मयूरेषु विश्वव्यापी सदावतु अनुक्तमपि यतस्थानं धूम्रकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धिश आग्नेय्यां सिद्धिदायकः दक्षिणस्य मुमापुत्रौ नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्याद् वायव्यां गजकर्णकः कौबेर्यां निधिपः पाया दीशान्यामीशनन्दनः दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत राक्षसासुरवेताल ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वं तमः स्मृतिं ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं दयां कुलं वपुरधनं च धान्यं च गृहान् दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशो वतात् सदा कपिलो जाविकं पातु गवाश्च विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेत् यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं प्राप्नुयात् ध्रुवं मारणोच्चाटनाकर्ष स्तम्भमोहनकर्मणि सप्तवारं पठेद्यस्तु दिनानामेकविंशतिं तत फलमवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावत् दिनानि यः कारागृहे गतं सद्यो राज्ञा वन्द्यं च मोचयेत् राजदर्शनवेलायां पठेदेतद् त्रिवारतः स राजानं वशं नीत्वा प्रकृतिं च सभां जयेत् इदं गणेशकवचं मुदगलेन समीरितं कश्यपाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं सर्वरक्षाकरं सर्व मनः कामप्रपूरकम् अनेनास्य कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवसम्भवा श्रीधूमावती कवचम् श्रीपार्वत्युवाच धूमावत्यर्चनं शम्भो श्रुतं विस्तरतो मया कवचं श्रोतुमिच्छामि तस्यादेव वदस्व मे श्रीभैरव उवाच शृणु देवी परं गुह्यं न प्रकाश्यं कलौ युगे कवचं श्रीधूमावत्या शत्रुनिग्रहकारकं ब्रह्माद्या देवी सततं यद्वशादरिघातिनः योगिनो भवशत्रुघ्ना यस्या ध्यानप्रभावतः ॐ अस्य श्रीधूमावती कवचस्य पिप्पलाद ऋषिः अनुष्टुप्छन्दः श्रीधूमावती देवता धूम्बीजं स्वाहा शक्तिः धूमावती कीलकं शत्रुहनने पाठे विनियोगः ॐ धूम्बीजं मे शिरः पातु
धूम्ललाटं सदावतु धूमानेत्रयुगं पातु वतीकर्णौ सदावतु दीर्घातोदरमध्येतु नाभिं मे मलिनाम्बरा शूर्पहन्ता पातु गुह्यं वृक्षा रक्षतु जानुनी मुखं मे पातु भीमाख्या स्वाहा रक्षतु नासिकां सर्वं विद्यावतु कण्ठं विवर्णा बाहुयुग्मकं चञ्चला हृदयं पातु धृष्टा पार्श्वं सदावतु धूमहस्ता सदा पातु पादौ पातु भयावहा प्रवृद्धरो मातु वृषां कुटिला कुटिलेक्षणा श्रुतपिपासार्दिता देवी भयदा कलहप्रिया सर्वाङ्गं पातु मे देवी सर्वशत्रुविनाशिनी इति ते कवचं पुण्यं कथितं भुवि दुर्लभं न प्रकाश्यं न प्रकाश्यं न प्रकाश्यं कलौ युगे पठनीयं महादेवी त्रिसन्ध्यं ध्यानतत्परेः दुष्टाभिचारो देवेशी तदगात्रं नैव संस्पृशेत् त्यागेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायान्तु मयूरवाहनमिमं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं काश्यपः पातु भ्रूयुगन्तो महोदरः नयने भालचन्द्रस्तु गजास्यत्वोष्ठपल्लवौ जिह्वां पातु गणक्रीडाश् चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशपाणिस्तु नासिकायां चिन्तितार्थदः गणेशस्तो मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बोजठरं महान् धराधरः पातु पार्श्वे पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुजङ्घी ऊरो मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलीश्च नखान् पातु पदमहस्तोरिनाशनः सर्वाङ्गानि मयूरेषु विश्वव्यापी सदावतु अनुक्तमपि यतस्थानं धूम्रकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धिश आग्नेय्यां सिद्धिदायकः दक्षिणस्य मुमापुत्रौ नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्याद् वायव्यां गजकर्णकः कौबेर्यां निधिपः पाया दीशान्यामीशनन्दनः दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत राक्षसासुरवेताल ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वं तमः स्मृतिं ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं दयां कुलं वपुरधनं च धान्यं च गृहान् दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जाविकं पातु गवाश्च विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेत् यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं प्राप्नुयात् ध्रुवम् मारणोच्चाटनाकर्ष स्तम्भमोहनकर्मणि
सप्तवारं पठेद्यस्तु दिनानामेकविंशतिं तत फलमवाप्नोति साधको नात्र संशयः। एकविंशतिवारं च पठेत्तावत् दिनानि यः कारागृहे गतं सद्यो राज्ञा वन्द्यं च मोचयेत्। राजदर्शनवेलायां पठेदेतद् त्रिवारतः स राजानं वशं नीत्वा प्रकृतिं च सभां जयेत्। इदं गणेशकवचं मुद्गलेन समीरितं कश्यपाय च तेनाथ माण्डव्याय महर्षये। मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं। सर्वरक्षाकरं सर्व मनः कामप्रपूरकम् अनेनास्य कृता रक्षा न बाधास्य भवेत् क्वचित्। राक्षसासुरवेताल दैत्यदानवसम्भवा श्रीधूमावती कवचम्। श्रीपार्वत्युवाच धूमावत्यर्चनं शम्भो श्रुतं विस्तरतो मया कवचं श्रोतुमिच्छामि तस्यादेव वदस्व मे। श्रीभैरव उवाच शृणु देवी परं गुह्यं न प्रकाश्यं कलौ युगे कवचं श्रीधूमावत्या शत्रुनिग्रहकारकं। ब्रह्माद्या देवी सततं यदवशादरिघातिनः योगिनो भव शत्रुघ्ना यस्या ध्यानप्रभावतः। ॐ अस्य श्रीधूमावती कवचस्य पिप्पलाद ऋषिः अनुष्टुप् छन्दः। श्रीधूमावती देवता धूमबीजं स्वाहा शक्तिः धूमावती कीलकं शत्रुहनने पाठे विनियोगः। ॐ धूमबीजं मे शिरः पातु धूम्ललाटं सदावतु धूमानेत्रयुगं पातु वती कर्णौ सदावतु दीर्घातोदरमद्येतु नाभिं मे मलिनाम्बरा। शूर्पहन्ता पातु गुह्यं वृक्षा रक्षतु जानुनी मुखं मे पातु भीमाख्या स्वाहा रक्षतु नासिकां। सर्वं विद्यावतु कण्ठं विवर्णा बाहुयुग्मकं चञ्चला हृदयं पातु धृष्टा पार्श्वं सदावतु धूमहस्ता सदा पातु पादौ पातु भयावहा। प्रवृद्धरो मातु वृषां कुटिला कुटिलेक्षणा श्रुतपिपासार्दिता देवी भयदा कलहप्रिया। सर्वाङ्गं पातु मे देवी सर्वशत्रुविनाशिनी। इति ते कवचं पुण्यं कथितं भुवि दुर्लभं न प्रकाश्यं न प्रकाश्यं न प्रकाश्यं कलौ युगे। पठनीयं महादेवी त्रिसन्ध्यं ध्यानतत्परेः दुष्टाभिचारो देवेशी तदगात्रं नैव संस्पृशेत्। त्यागेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायान्तु मयूरवाहनमिमं षड्बाहुकं सिद्धिदं। द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः। ललाटं काश्यपः पातु भ्रूयुगन्तो महोदरः। नयने भालचन्द्रस्तु गजास्यत्तोष्ठपल्लवौ जिह्वां पातु गणक्रीडाश् चिबुकं गिरिजासुतः। वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः। श्रवणौ पाशपाणिस्तु नासिकायां चिन्तितार्थदः। गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः। स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः। हृदयं गणनाथस्तु हेरम्बोजठरं महान्। धराधरः पातु पार्श्वे पृष्ठं विघ्नहरः शुभः। लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः। गणक्रीडो जानुजङ्घी पूरो मङ्गलमूर्तिमान्। एकदन्तो महाबुद्धिः
पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलीश्च नखान् पातु पदमहस्तोरिनाशनः सर्वाङ्गानि मयूरेषु विश्वव्यापी सदावतु अनुक्तमपि यतस्थानं धूम्रकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धिश आग्नेय्यां सिद्धिदायकः दक्षिणस्य मुमापुत्रौ नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्याद् वायव्यां गजकर्णकः कौबेर्यां निधिपः पाया दीशान्यामीशनन्दनः दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत राक्षसासुरवेताल ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वं तमः स्मृतिं ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं दयां कुलं वपुरधनं च धान्यं च गृहान् दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशो वतात् सदा कपिलो जाविकं पातु गवाश्च विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेत् यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं प्राप्नुयात् ध्रुवम् मारणोच्चाटनाकर्ष स्तम्भमोहनकर्मणि सप्तवारं पठेद्यस्तु दिनानामेकविंशतिं तत्फलमवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावत् दिनानि यः कारागृहगतं सद्यो राज्ञा वन्द्यं च मोचयेत् राजदर्शनवेलायां पठेदेतद् त्रिवारतः स राजानं वशं नीत्वा प्रकृतिं च सभां जयेत् इदं गणेशकवचं मुद्गलेन समीरितं कश्यपाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं सर्वरक्षाकरं सर्व मनः कामप्रपूरकम् अनेनास्य कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवसम्भवा श्रीधूमावती कवचम् श्रीपार्वत्युवाच धूमावत्यर्चनं शम्भो श्रुतं विस्तरतो मया कवचं श्रोतुमिच्छामि तस्यादेव वदस्व मे श्रीभैरव उवाच शृणु देवी परं गुह्यं न प्रकाश्यं कलौ युगे कवचं श्रीधूमावत्या शत्रुनिग्रहकारकं ब्रह्माद्या देवी सततं यद्वशादरिघातिनः योगिनो भवशत्रुघ्ना यस्या ध्यानप्रभावतः ॐ अस्य श्रीधूमावती कवचस्य पिप्पलादऋषिः अनुष्टुप्छन्दः श्रीधूमावती देवता धूम्बीजं स्वाहा शक्तिः धूमावती कीलकं शत्रुहनने पाठे विनियोगः ॐ धूम्बीजं मे शिरः पातु धूम्ललाटं सदावतु धूमानेत्रयुगं पातु वती कर्णौ सदावतु दीर्घातोदरमध्येतु नाभिं मे मलिनाम्बरा शूर्पहन्ता पातु गुह्यं वृक्षा रक्षतु जानुनि मुखं मे पातु भीमाख्या स्वाहा रक्षतु नासिकां सर्वं विद्यावतु कण्ठं विवर्णा बाहुयुग्मकं चञ्चला हृदयं पातु धृष्टा पार्श्वं सदावतु धूमहस्ता सदा पातु पादौ पातु भयावहा प्रवृद्धरो मातु वृषां कुटिला कुटिलेक्षणा
श्रुतपिपासार्दिता देवी भयदा कलहप्रिया सर्वाङ्गं पातु मे देवी सर्वशत्रुविनाशिनी इति ते कवचं पुण्यं कथितं भुवि दुर्लभं न प्रकाश्यं कलौ युगे पठनीयं महादेवी त्रिसन्ध्यं ध्यानतत्परेः दुष्टाभिचारो देवेशी तदगात्रं नैव संस्पृशेत्।